The Bhagavad Gita has a total number of 700 verses. It has 18 chapters. Each chapter has been given a name. For the benefit of the learners, the chapter's name and the number of verses will be given. Chapter 1, The Yoga of Dejection of Arjuna, 47 verses. ॐ श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अथ प्रथमोऽध्यायः। अर्जुनविषादयोगः। अर्जुनविषादयोगः। धृतराष्ट्र उवाच। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। समवेतायुयुत्सवः। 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 मामकाः पाण्डवाश्चैव। मामकाः पाण्डवाश्चैव। मामकाः पाण्डवाश्चैव। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। सञ्जय उवाच। सञ्जय उवाच। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। व्यूढम् दुर्योधनस्तदा। व्यूढम् दुर्योधनस्तदा। व्यूढम् दुर्योधनस्तदा। आचार्यमुपसङ्गम्य। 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 राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। पश्यैताम् पाण्डुपुत्राणाम्। पश्यैताम् पाण्डुपुत्राणाम्। पश्यैताम् पाण्डुपुत्राणाम्। आचार्यमहतीम् च मूम्। आचार्यमहतीम् च मूम्। आचार्यमहतीम् च मूम्। व्यूढाम् द्रुपदपुत्रेण। व्यूढाम् द्रुपदपुत्रेण। व्यूढाम् द्रुपदपुत्रेण। तव शिष्येण धीमता। तव शिष्येण धीमता। तव शिष्येण धीमता। अत्र शूरा महेश्वासा। अत्र शूरा महेश्वासा। अत्र शूरा महेश्वासा। भीमार्जुनसमायुधि। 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 युयुधानो विराटश्च। युयुधानो विराटश्च। युयुधानो विराटश्च। द्रुपदश्च महारथः। द्रुपदश्च महारथः। द्रुपदश्च महारथः। धृष्टकेतुश्चेकितानः। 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 काशिराजश्च वीर्यवान्। काशिराजश्च वीर्यवान्। काशिराजश्च वीर्यवान्। पुरुजित्कुन्तिभोजश्च। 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 शैब्यश्च नरपुङ्गवः। शैब्यश्च नरपुङ्गवः। शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्तः। युधामन्युश्च विक्रान्तः। युधामन्युश्च विक्रान्तः। उत्तमौजाश्च वीर्यवान्। उत्तमौजाश्च वीर्यवान्। उत्तमौजाश्च वीर्यवान्। सौभद्रो द्रौपदेयाश्च। सौभद्रो द्रौपदेयाश्च। सौभद्रो द्रौपदेयाश्च। सर्व एव महारथाः। सर्व एव महारथाः। सर्व एव महारथाः। अस्माकं तु विशिष्टाये। अस्माकं तु विशिष्टाये। अस्माकं तु विशिष्टाये। तान्निबोध द्विजोत्तमा। तान्निबोध द्विजोत्तमा। तान्निबोध द्विजोत्तमा। नायका मम सैन्यस्य। नायका मम सैन्यस्य। नायका मम सैन्यस्य। संज्ञार्थं तान् ब्रवीमि ते। संज्ञार्थं तान् ब्रवीमि ते। संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च। भवान् भीष्मश्च कर्णश्च। भवान् भीष्मश्च कर्णश्च। कृपश्च समितिञ्जयः। कृपश्च समितिञ्जयः। कृपश्च समितिञ्जयः। अश्वत्थामा विकर्णश्च। अश्वत्थामा विकर्णश्च। अश्वत्थामा विकर्णश्च। सौमदत्तिस्तथैव च। सौमदत्तिस्तथैव च। सौमदत्तिस्तथैव च। अन्ये च बहवः शूराः। अन्ये च बहवः शूराः। अन्ये च बहवः शूराः। मदर्थे त्यक्तजीविताः। मदर्थे त्यक्तजीविताः। मदर्थे त्यक्तजीविताः। नानाशस्त्रप्रहरणाः। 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 सर्वे युद्धविशारदाः। सर्वे युद्धविशारदाः। सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकम्। अपर्याप्तं तदस्माकम्। अपर्याप्तं तदस्माकम्। बलं भीष्माभिरक्षितम्। बलं भीष्माभिरक्षितम्। बलं भीष्माभिरक्षितम्। पर्याप्तं त्विदमेतेषाम्। पर्याप्तं त्विदमेतेषाम्। पर्याप्तं त्विदमेतेषाम्। बलं भीमाभिरक्षितम्। बलं भीमाभिरक्षितम्। बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु। अयनेषु च सर्वेषु। अयनेषु च सर्वेषु। यथा भागमवस्थिताः। यथा भागमवस्थिताः। यथा भागमवस्थिताः। भीष्ममेवाभिरक्षन्तु। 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 भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षम्। तस्य सञ्जनयन् हर्षम्। तस्य सञ्जनयन् हर्षम्। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। सिंहनादं विनद्योच्चैः। सिंहनादं विनद्योच्चैः। सिंहनादं विनद्योच्चैः। शङ्खं दध्मौ प्रतापवान्। शङ्खं दध्मौ प्रतापवान्। शङ्खं दध्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च। ततः शङ्खाश्च भैर्यश्च। ततः शङ्खाश्च भैर्यश्च। पणवानकगोमुखाः। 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 सहसैवाभ्यहन्यन्त। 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 सशब्दस्तुमुलोऽभवत्। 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 ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। दिव्यौ शङ्खौ प्रदध्मतुः। दिव्यौ शङ्खौ प्रदध्मतुः। दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशो। पाञ्चजन्यं हृषीकेशो। पाञ्चजन्यं हृषीकेशो। देवदत्तं धनञ्जयः। देवदत्तं धनञ्जयः। देवदत्तं धनञ्जयः। पौण्ड्रं दध्मौ महाशङ्खम्। पौण्ड्रं दध्मौ महाशङ्खम्। पौण्ड्रं दध्मौ महाशङ्खम्। भीमकर्मावृकोदरः। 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 अनन्तविजयं राजा। अनन्तविजयं राजा। अनन्तविजयं राजा। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सह देवश्च। नकुलः सह देवश्च। नकुलः सह देवश्च। सुघोषमणिपुष्पकौ। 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 काश्यश्च परमेश्वासः। काश्यश्च परमेश्वासः। काश्यश्च परमेश्वासः। शिखण्डी च महारथः। शिखण्डी च महारथः। शिखण्डी च महारथः। धृष्टद्युम्नो विराटश्च। धृष्टद्युम्नो विराटश्च। धृष्टद्युम्नो विराटश्च। सात्यकिश्चापराजितः। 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 द्रुपदो द्रौपदेयाश्च। द्रुपदो द्रौपदेयाश्च। द्रुपदो द्रौपदेयाश्च। सर्वशः पृथिवीपते। सर्वशः पृथिवीपते। सर्वशः पृथिवीपते। सौभद्रश्च महाबाहुः। सौभद्रश्च महाबाहुः। सौभद्रश्च महाबाहुः। शङ्खान् दध्मुः पृथक् पृथक्। शङ्खान् दध्मुः पृथक् पृथक्। शङ्खान् दध्मुः पृथक् पृथक्। सघोषो धार्तराष्ट्राणाम्। सघोषो धार्तराष्ट्राणाम्। सघोषो धार्तराष्ट्राणाम्। हृदयानि व्यदारयत्। हृदयानि व्यदारयत्। हृदयानि व्यदारयत्। नभश्च पृथिवीं चैव। नभश्च पृथिवीं चैव। नभश्च पृथिवीं चैव। तुमुलो व्यनुनादयन्। तुमुलो व्यनुनादयन्। तुमुलो व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा। अथ व्यवस्थितान् दृष्ट्वा। अथ व्यवस्थितान् दृष्ट्वा। धार्तराष्ट्रान् कपिध्वजः। धार्तराष्ट्रान् कपिध्वजः। धार्तराष्ट्रान् कपिध्वजः। प्रवृत्ते शस्त्रसम्पाते। प्रवृत्ते शस्त्रसम्पाते। प्रवृत्ते शस्त्रसम्पाते। धनुरुद्यम्य पाण्डवः। धनुरुद्यम्य पाण्डवः। धनुरुद्यम्य पाण्डवः। हृषीकेशं तदा वाक्यम्। हृषीकेशं तदा वाक्यम्। हृषीकेशं तदा वाक्यम्। इदमाह महीपते। इदमाह महीपते। इदमाह महीपते। अर्जुन उवाच। अर्जुन उवाच। सेनयोरुभयोर्मध्ये। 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 रथं स्थापय मेच्युत। रथं स्थापय मेच्युत। रथं स्थापय मेच्युत। यावदेतान्निरीक्षेऽहम्। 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 योद्धुकामानवस्थितान्। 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 कैर्मया सह योद्धव्यम्। कैर्मया सह योद्धव्यम्। कैर्मया सह योद्धव्यम्। अस्मिन् रणसमुद्यमे। अस्मिन् रणसमुद्यमे। अस्मिन् रणसमुद्यमे। योत्स्यमानानवेक्षेऽहम्। योत्स्यमानानवेक्षेऽहम्। योत्स्यमानानवेक्ष्येऽहम्। य एतेऽत्र समागताः। य एतेऽत्र समागताः। य एतेऽत्र समागताः। धार्तराष्ट्रस्य दुर्बुद्धेः। धार्तराष्ट्रस्य दुर्बुद्धेः। धार्तराष्ट्रस्य दुर्बुद्धेः। युद्धे प्रियचिकीर्षवः। युद्धे प्रियचिकीर्षवः। युद्धे प्रियचिकीर्षवः। सञ्जय उवाच। सञ्जय उवाच। एवमुक्तो हृषीकेशो। एवमुक्तो हृषीकेशो। एवमुक्तो हृषीकेशो। गुडाकेशेन भारत। गुडाकेशेन भारत। गुडाकेशेन भारत। सेनयोरुभयोर्मध्ये। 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 स्थापयित्वा रथोत्तमम्। स्थापयित्वा रथोत्तमम्। स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः। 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 सर्वेषाम् च महीक्षिताम्। सर्वेषाम् च महीक्षिताम्। सर्वेषाम् च महीक्षिताम्। उवाच पार्थ पश्यैतान्। उवाच पार्थ पश्यैतान्। उवाच पार्थ पश्यैतान्। समवेतान् कुरूनिति। समवेतान् कुरूनिति। समवेतान् कुरूनिति। तत्रापश्यत् स्थितान् पार्थः। तत्रापश्य स्थितान् पार्थः। तत्रापश्य स्थितान् पार्थः। पितॄनथ पितामहान्। पितॄनथ पितामहान्। पितॄनथ पितामहान्। आचार्यान् मातुलान् भ्रातॄन्। आचार्यान् मातुलान् भ्रातॄन्। आचार्यान् मातुलान् भ्रातॄन्। पुत्रान् पौत्रान् सखींस्तथा। पुत्रान् पौत्रान् सखींस्तथा। पुत्रान् पौत्रान् सखींस्तथा। श्वशुरान् सुहृदश्चैव। श्वशुरान् सुहृदश्चैव। श्वशुरान् सुहृदश्चैव। सेनयोरुभयोरपि। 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 तान् समीक्ष्य स कौन्तेयः। तान् समीक्ष्य स कौन्तेयः। तान् समीक्ष्य स कौन्तेयः। सर्वान् बन्धूनवस्थितान्। सर्वान् बन्धूनवस्थितान्। सर्वान् बन्धूनवस्थितान्। कृपया परयाविष्टो। कृपया परयाविष्टो। कृपया परयाविष्टो। विषीदन्निदमब्रवीत्। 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 अर्जुन उवाच। अर्जुन उवाच। दृष्ट्वेमं स्वजनं कृष्ण। दृष्ट्वेमं स्वजनं कृष्ण। दृष्ट्वेमं स्वजनं कृष्ण। युयुत्सुं समुपस्थितम्। युयुत्सुं समुपस्थितम्। युयुत्सुं समुपस्थितम्। सीदन्ति मम गात्राणि। सीदन्ति मम गात्राणि। सीदन्ति मम गात्राणि। मुखं च परिशुष्यति। मुखं च परिशुष्यति। मुखं च परिशुष्यति। वेपथुश्च शरीरे मे। वेपथुश्च शरीरे मे। वेपथुश्च शरीरे मे। रोमहर्षश्च जायते। रोमहर्षश्च जायते। रोमहर्षश्च जायते। गाण्डीवं स्रंसते हस्तात्। गाण्डीवं स्रंसते हस्तात्। गाण्डीवं स्रंसते हस्तात्। त्वक्चैव परिदह्यते। त्वक्चैव परिदह्यते। त्वक्चैव परिदह्यते। न च शक्नोम्यवस्थातुम्। न च शक्नोम्यवस्थातुम्। न च शक्नोम्यवस्थातुम्। भ्रमतीव च मे मनः। भ्रमतीव च मे मनः। भ्रमतीव च मे मनः। निमित्तानि च पश्यामि। निमित्तानि च पश्यामि। निमित्तानि च पश्यामि। विपरीतानि केशव। विपरीतानि केशव। विपरीतानि केशव। न च श्रेयोऽनुपश्यामि। न च श्रेयोऽनुपश्यामि। न च श्रेयोऽनुपश्यामि। हत्वा स्वजनमाहवे। हत्वा स्वजनमाहवे। हत्वा स्वजनमाहवे। न काङ्क्षे विजयं कृष्ण। न काङ्क्षे विजयं कृष्ण। न काङ्क्षे विजयं कृष्ण। न च राज्यं सुखानि च। न च राज्यं सुखानि च। न च राज्यं सुखानि च। किन्नो राज्येन गोविन्द। किन्नो राज्येन गोविन्द। किन्नो राज्येन गोविन्द। किं भोगैर्जीवितेन वा। किं भोगैर्जीवितेन वा। किं भोगैर्जीवितेन वा। येषामर्थे काङ्क्षितं नो। येषामर्थे काङ्क्षितं नो। येषामर्थे काङ्क्षितम् नो राज्यं भोगाः सुखानि च। राज्यम् भोगाः सुखानि च। राज्यम् भोगाः सुखानि च। त इमे अवस्थिता युद्धे। त इमे अवस्थिता युद्धे। त इमे अवस्थिता युद्धे। प्राणांस्त्यक्त्वा धनानि च। प्राणांस्त्यक्त्वा धनानि च। प्राणांस्त्यक्त्वा धनानि च। आचार्याः पितरः पुत्राः। आचार्याः पितरः पुत्राः। आचार्याः पितरः पुत्राः। तथैव च पितामहाः। तथैव च पितामहाः। तथैव च पितामहाः। मातुलाः श्वशुराः पौत्राः। मातुलाः श्वशुराः पौत्राः। मातुलाः श्वशुराः पौत्राः। श्यालाः सम्बन्धिनस्तथा। श्यालाः सम्बन्धिनस्तथा। श्यालाः सम्बन्धिनस्तथा। एतान्न हन्तुमिच्छामि। एतान्न हन्तुमिच्छामि। एतान्न हन्तुमिच्छामि। घ्नतोऽपि मधुसूदन। घ्नतोऽपि मधुसूदन। घ्नतोऽपि मधुसूदन। अपि त्रैलोक्यराज्यस्य। अपि त्रैलोक्यराज्यस्य। अपि त्रैलोक्यराज्यस्य। हेतोः किन्नु महीकृते। हेतोः किन्नु महीकृते। हेतोः किन्नु महीकृते। निहत्यधार्तराष्ट्रान्नः। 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 का प्रीतिः स्याज्जनार्दन। का प्रीतिः स्याज्जनार्दन। का प्रीतिः स्याज्जनार्दन। पापमेवाश्रयेदस्मान्। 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 हत्वैतानाततायिनः। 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 तस्मान्नार्हा वयं हन्तुम्। तस्मान्नार्हा वयं हन्तुम्। तस्मान्नार्हा वयं हन्तुम्। धार्तराष्ट्रान् स्वबान्धवान्। धार्तराष्ट्रान् स्वबान्धवान्। धार्तराष्ट्रान् स्वबान्धवान्। स्वजनं हि कथं हत्वा। स्वजनं हि कथं हत्वा। स्वजनं हि कथं हत्वा। सुखिनः स्याम माधव। सुखिनः स्याम माधव। सुखिनः स्याम माधव। यद्यप्येतेन पश्यन्ति। यद्यप्येतेन पश्यन्ति। यद्यप्येतेन पश्यन्ति। लोभोपहत चेतसः। लोभोपहत चेतसः। लोभोपहत चेतसः। कुलक्षयकृतं दोषम्। कुलक्षयकृतं दोषम्। कुलक्षयकृतं दोषम्। मित्रद्रोहे च पातकम्। मित्रद्रोहे च पातकम्। मित्रद्रोहे च पातकम्। कथं न ज्ञेयमस्माभिः। कथं न ज्ञेयमस्माभिः। कथं न ज्ञेयमस्माभिः। पापादस्मान्निवर्तितुम्। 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 कुलक्षयकृतं दोषम्। कुलक्षयकृतं दोषम्। कुलक्षयकृतं दोषम्। प्रपश्यद्भिर्जनार्दन। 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 कुलक्षये प्रणश्यन्ति। कुलक्षये प्रणश्यन्ति। कुलक्षये प्रणश्यन्ति। कुलधर्माः सनातनाः। कुलधर्माः सनातनाः। कुलधर्माः सनातनाः। धर्मे नष्टे कुलं कृत्स्नम्। धर्मे नष्टे कुलं कृत्स्नम्। धर्मे नष्टे कुलं कृत्स्नम्। अधर्मोऽभिभवत्युत। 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 अधर्माभिभवात् कृष्ण। अधर्माभिभवात् कृष्ण। अधर्माभिभवात् कृष्ण। प्रदुष्यन्ति कुलस्त्रियः। प्रदुष्यन्ति कुलस्त्रियः। प्रदुष्यन्ति कुलस्त्रियः। स्त्रीषु दुष्टासु वार्ष्णेय। स्त्रीषु दुष्टासु वार्ष्णेय। स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। जायते वर्णसङ्करः। जायते वर्णसङ्करः। सङ्करो नरकायैव। सङ्करो नरकायैव। सङ्करो नरकायैव। कुलघ्नानां कुलस्य च। कुलघ्नानां कुलस्य च। कुलघ्नानां कुलस्य च। पतन्ति पितरो ह्येषाम्। पतन्ति पितरो ह्येषाम्। पतन्ति पितरो ह्येषाम्। लुप्तपिण्डोदकक्रियाः। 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 दोषैरेतैः कुलघ्नानाम्। दोषैरेतैः कुलघ्नानाम्। दोषैरेतैः कुलघ्नानाम्। वर्णसङ्करकारकैः। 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 उत्साद्यन्ते जातिधर्माः। उत्साद्यन्ते जातिधर्माः। उत्साद्यन्ते जातिधर्माः। कुलधर्माश्च शाश्वताः। कुलधर्माश्च शाश्वताः। कुलधर्माश्च शाश्वताः। उत्सन्नकुलधर्माणाम्। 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 मनुष्याणाम् जनार्दन। मनुष्याणाम् जनार्दन। मनुष्याणाम् जनार्दन। नरके नियतं वासो। नरके नियतं वासो। नरके नियतं वासो। भवतीत्यनुशुश्रुमा। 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 अहो बत महत्पापम्। अहो बत महत्पापम्। अहो बत महत्पापम्। कर्तुं व्यवसिता वयम्। कर्तुं व्यवसिता वयम्। कर्तुं व्यवसिता वयम्। यद्राज्यसुखलोभेन। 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 हन्तुं स्वजनमुद्यताः। हन्तुं स्वजनमुद्यताः। हन्तुं स्वजनमुद्यताः। यदि मामप्रतीकारम्। यदि मामप्रतीकारम्। यदि मामप्रतीकारम्। अशस्त्रं शस्त्रपाणयः। अशस्त्रं शस्त्रपाणयः। अशस्त्रं शस्त्रपाणयः। धार्तराष्ट्रारणे हन्युः। धार्तराष्ट्रारणे हन्युः। धार्तराष्ट्रारणे हन्युः। तन्मे क्षेमतरं भवेत्। तन्मे क्षेमतरं भवेत्। तन्मे क्षेमतरं भवेत्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वार्जुनः सङ्ख्ये। एवमुक्त्वार्जुनः सङ्ख्ये। एवमुक्त्वार्जुनः सङ्ख्ये। रथोपस्थ उपाविशत्। रथोपस्थ उपाविशत्। रथोपस्थ उपाविशत्। विसृज्य सशरं चापम्। विसृज्य सशरं चापम्। विसृज्य सशरं चापम्। शोकसंविग्नमानसः। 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 ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। अर्जुनविषादयोगो नाम। अर्जुनविषादयोगो नाम। प्रथमोऽध्यायः। प्रथमोऽध्यायः। Chapter 2, Sankhya Yoga, the Yoga of Knowledge, 72 verses. अथ द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। साङ्ख्ययोगः। साङ्ख्ययोगः। सञ्जय उवाच। सञ्जय उवाच। तं तथा कृपयाविष्टम्। तं तथा कृपयाविष्टम्। तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम्। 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 विषीदन्तमिदं वाक्यम्। विषीदन्तमिदं वाक्यम्। विषीदन्तमिदं वाक्यम्। उवाच मधुसूदनः। उवाच मधुसूदनः। उवाच मधुसूदनः। श्रीभगवानुवाच। श्रीभगवानुवाच। कुतस्त्वाकश्मलमिदम्। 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 विषमे समुपस्थितम्। विषमे समुपस्थितम्। विषमे समुपस्थितम्। अनार्यजुष्टमस्वर्ग्यम्। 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 अकीर्तिकरमर्जुन। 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 क्लैब्यं मास्मगमः पार्थ। क्लैब्यं मास्मगमः पार्थ। क्लैब्यं मास्मगमः पार्थ। नैतत्त्वय्युपपद्यते। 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 क्षुद्रं हृदयदौर्बल्यम्। क्षुद्रं हृदयदौर्बल्यम्। क्षुद्रं हृदयदौर्बल्यम्। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच। अर्जुन उवाच। कथं भीष्ममहं सङ्ख्ये। कथं भीष्ममहं सङ्ख्ये। कथं भीष्ममहं सङ्ख्ये। द्रोणं च मधुसूदन। द्रोणं च मधुसूदन। द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि। इषुभिः प्रतियोत्स्यामि। इषुभिः प्रतियोत्स्यामि। पूजार्हा वरिसूदन। पूजार्हा वरिसूदन। पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान्। गुरून् हत्वा हि महानुभावान्। गुरून् हत्वा हि महानुभावान्। श्रेयो भोक्तुम्। श्रेयो भोक्तुम्। श्रेयो भोक्तुम्। भैक्ष्यमपीह लोके। भैक्ष्यमपीह लोके। भैक्ष्यमपीह लोके। हत्वार्थकामांस्तु। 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 गुरूनिहैव। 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 भुञ्जीय भोगान्। भुञ्जीय भोगान्। भुञ्जीय भोगान्। रुधिरप्रदिग्धान्। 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 न चैतद्विद्मः। न चैतद्विद्मः। न चैतद्विद्मः। कतरन्नो गरीयो। कतरन्नो गरीयो। कतरन्नो गरीयो। यद्वा जयेम। यद्वा जयेम। यद्वा जयेम। यदि वा नो जयेयुः। यदि वा नो जयेयुः। यदि वा नो जयेयुः। यानेव हत्वा। यानेव हत्वा। यानेव हत्वा। न जिजीविषामः। न जिजीविषामः। न जिजीविषामः। तेव स्थिताः। तेव स्थिताः। तेव स्थिताः। प्रमुखे धार्तराष्ट्राः। प्रमुखे धार्तराष्ट्राः। प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः। कार्पण्यदोषोपहतः स्वभावः। कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वाम्। पृच्छामि त्वाम्। पृच्छामि त्वाम्। धर्मसम्मूढचेताः। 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 यच्छ्रेयः स्यात्। यच्छ्रेयः स्यात्। यच्छ्रेयः स्यात्। निश्चितं ब्रूहि तन्मे। निश्चितं ब्रूहि तन्मे। निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहम्। शिष्यस्तेऽहम्। शिष्यस्तेऽहम् शाधि मां त्वां प्रपन्नम् शाधि मां त्वां प्रपन्नम् शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि न हि प्रपश्यामि न हि प्रपश्यामि ममापनुद्यात् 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 यच्छोकमुच्छोषणम् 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 इन्द्रियाणाम् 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 अवाप्य भूमौ अवाप्य भूमौ अवाप्य भूमौ असपत्नमृद्धम् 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 राज्यं सुराणामपि राज्यं सुराणामपि राज्यं सुराणामपि चाधिपत्यम्। चाधिपत्यम् चाधिपत्यम्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा हृषीकेशम् एवमुक्त्वा हृषीकेशम् एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तप गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् नयोत्स्य इति गोविन्दम् न्ययोत्स्य इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः। उक्त्वा तूष्णीम् बभूवः उक्त्वा तूष्णीम् बभूवः। तमुवाच हृषीकेशः तमुवाच हृषीकेशः तमुवाच हृषीकेशः प्रहसन्निव भारत प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये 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 विषीदन्तमिदं वचः विषीदन्तमिदं वचः विषीदन्तमिदं वचः। श्रीभगवानुवाच। श्रीभगवानुवाच। अशोच्यानन्वशोचस्त्वम् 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 प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषसे गतासून गतासूंश्च गतासून गतासूंश्च गतासून गतासूंश्च नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वेवाहं जातु नासं न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न त्वं नेमे जनाधिपाः न त्वं नेमे जनाधिपाः न चैव न भविष्यामः न चैव न भविष्यामः न चैव न भविष्यामः। सर्वे वयमतः परम् सर्वे वयमतः परम् सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा कौमारं यौवनं जरा कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः। धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः शीतोष्णसुखदुःखदाः शीतोष्णसुखदुःखदाः। आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः। तां तितिक्षस्व भारत तां तितिक्षस्व भारत तां तितिक्षस्व भारत। यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ। समदुःखसुखं धीरम् समदुःखसुखं धीरम्। समदुःखसुखम् धीरम् सोऽमृतत्वाय कल्पते। सोऽमृतत्वाय कल्पते। सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो। नासतो विद्यते भावो। नासतो विद्यते भावो। नाभावो विद्यते सतः। नाभावो विद्यते सतः। नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः। उभयोरपि दृष्टोऽन्तः। उभयोरपि दृष्टोऽन्तः। त्वनयोस्तत्त्वदर्शिभिः। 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 अविनाशि तु तद्विद्धि। अविनाशि तु तद्विद्धि। अविनाशि तु तद्विद्धि। येन सर्वमिदं ततम्। येन सर्वमिदं ततम्। येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य। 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 न कश्चित् कर्तुमर्हति। न कश्चित् कर्तुमर्हति। न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा। अन्तवन्त इमे देहा। अन्तवन्त इमे देहा। नित्यस्योक्ताः शरीरिणः। नित्यस्योक्ताः शरीरिणः। नित्यस्योक्ताः शरीरिणः। अनाशिनो प्रमेयस्य। अनाशिनो प्रमेयस्य। अनाशिनो प्रमेयस्य। तस्माद्युध्यस्व भारत। तस्माद्युध्यस्व भारत। तस्माद्युध्यस्व भारत। य एनं वेत्ति हन्तारम्। य एनं वेत्ति हन्तारम्। य एनं वेत्ति हन्तारम्। यश्चैनं मन्यते हतम्। यश्चैनं मन्यते हतम्। यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो। उभौ तौ न विजानीतो। उभौ तौ न विजानीतो। नायं हन्ति न हन्यते। नायं हन्ति न हन्यते। नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित्। न जायते म्रियते वा कदाचित्। न जायते म्रियते वा कदाचित्। नायं भूत्वा। नायं भूत्वा। नायं भूत्वा। भविता वा न भूयः। भविता वा न भूयः। भविता वा न भूयः। अजो नित्यः। अजो नित्यः। अजो नित्यः। शाश्वतोऽयं पुराणो। शाश्वतोऽयं पुराणो। शाश्वतोऽयं पुराणो। न हन्यते। न हन्यते। न हन्यते। हन्यमाने शरीरे। हन्यमाने शरीरे। हन्यमाने शरीरे। वेदाविनाशिनं नित्यम्। वेदाविनाशिनं नित्यम्। वेदाविनाशिनं नित्यम्। य एनमजमव्ययम्। य एनमजमव्ययम्। य एनमजमव्ययम्। कथं स पुरुषः पार्थ। कथं स पुरुषः पार्थ। कथं स पुरुषः पार्थ। कङ्घातयति हन्तिकम्। कङ्घातयति हन्तिकम्। कङ्घातयति हन्तिकम्। वासांसि जीर्णानि। वासांसि जीर्णानि। वासांसि जीर्णानि। यथा विहाय। यथा विहाय। यथा विहाय। नवानि गृह्णाति। नवानि गृह्णाति। नवानि गृह्णाति। नरोपराणि। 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 तथा शरीराणि। तथा शरीराणि। तथा शरीराणि। विहाय जीर्णानि। विहाय जीर्णानि। विहाय जीर्णानि। अन्यानि संयाति। अन्यानि संयाति। अन्यानि संयाति। नवानि देहि। नवानि देहि। नवानि देहि। नैनं छिन्दन्ति शस्त्राणि। नैनं छिन्दन्ति शस्त्राणि। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। नैनं दहति पावकः। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न चैनं क्लेदयन्त्यापो। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। न शोषयति मारुतः। न शोषयति मारुतः। अच्छेद्योऽयम्। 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 अदाह्योऽयम्। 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 अक्लेद्यो शोष्य एव च। अक्लेद्यो शोष्य एव च। अक्लेद्यो शोष्य एव च। नित्यः सर्वगतस्थाणुः। नित्यः सर्वगतस्थाणुः। नित्यः सर्वगतस्थाणुः। अचलोऽयं सनातनः। अचलोऽयं सनातनः। अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम्। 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 अविकार्योऽयमुच्यते। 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 तस्मादेवं विदित्वैनम्। तस्मादेवं विदित्वैनम्। तस्मादेवं विदित्वैनम्। नानुशोचितुमर्हसि। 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 अथ चैनं नित्यजातम्। अथ चैनं नित्यजातम्। अथ चैनं नित्यजातम्। नित्यं वा मन्यसे मृतम्। नित्यं वा मन्यसे मृतम्। नित्यं वा मन्यसे मृतम्। तथापि त्वं महाबाहो। तथापि त्वं महाबाहो। तथापि त्वं महाबाहो। नैवं शोचितुमर्हसि। नैवं शोचितुमर्हसि। नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः। जातस्य हि ध्रुवो मृत्युः। जातस्य हि ध्रुवो मृत्युः। ध्रुवं जन्म मृतस्य च। ध्रुवं जन्म मृतस्य च। ध्रुवं जन्म मृतस्य च। तस्माद् अपरिहार्येऽर्थे। तस्मादपरिहार्येऽर्थे। तस्मादपरिहार्येऽर्थे। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि। अव्यक्तादीनि भूतानि। अव्यक्तादीनि भूतानि। व्यक्तमध्यानि भारत। व्यक्तमध्यानि भारत। व्यक्तमध्यानि भारत। अव्यक्तनिधनान्येव। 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 तत्र का परिदेवना। तत्र का परिदेवना। तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। श्रुत्वाप्येनं वेद न चैव कश्चित्। श्रुत्वाप्येनं वेद न चैव कश्चित्। देही नित्यमवध्योऽयम्। देही नित्यमवध्योऽयम्। देही नित्यमवध्योऽयम्। देहे सर्वस्य भारत। देहे सर्वस्य भारत। देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि। तस्मात् सर्वाणि भूतानि। तस्मात् सर्वाणि भूतानि। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य। स्वधर्ममपि चावेक्ष्य। स्वधर्ममपि चावेक्ष्य। न विकम्पितुमर्हसि। न विकम्पितुमर्हसि। न विकम्पितुमर्हसि। धर्म्याद्धियुद्धात् श्रेयोऽन्यत्। धर्म्याद्धियुद्धात् श्रेयोऽन्यत्। धर्म्याद्धियुद्धात् श्रेयोऽन्यत्। क्षत्रियस्य न विद्यते। क्षत्रियस्य न विद्यते। क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नम्। यदृच्छया चोपपन्नम्। यदृच्छया चोपपन्नम्। स्वर्गद्वारमपावृतम्। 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 सुखिनः क्षत्रियाः पार्थ। सुखिनः क्षत्रियाः पार्थ। सुखिनः क्षत्रियाः पार्थ। लभन्ते युद्धमीदृशम्। लभन्ते युद्धमीदृशम्। लभन्ते युद्धमीदृशम्। अत चेत्त्वमिमम् धर्म्यम्। अथ चेत्त्वमिमम् धर्म्यम्। अथ चेत्त्वमिमम् धर्म्यम्। सङ्ग्रामम् न करिष्यसि। सङ्ग्रामम् न करिष्यसि। सङ्ग्रामम् न करिष्यसि। ततः स्वधर्मम् कीर्तिम् च। ततः स्वधर्मम् कीर्तिम् च। ततः स्वधर्मम् कीर्तिम् च। हित्वा पापमवाप्स्यसि। हित्वा पापमवाप्स्यसि। हित्वा पापमवाप्स्यसि। अकीर्तिम् चापि भूतानि। अकीर्तिम् चापि भूतानि। अकीर्तिम् चापि भूतानि। कथयिष्यन्ति ते व्ययाम्। कथयिष्यन्ति ते व्ययाम्। कथयिष्यन्ति ते व्ययाम्। सम्भावितस्य चाकीर्तिः। सम्भावितस्य चाकीर्तिः। सम्भावितस्य चाकीर्तिः। मरणादतिरिच्यते। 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 भयाद्रणादुपरतम्। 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 मंस्यन्ते त्वाम् महारथाः। मंस्यन्ते त्वाम् महारथाः। मंस्यन्ते त्वाम् महारथाः। येषाम् च त्वम् बहुमतो। येषाम् च त्वम् बहुमतो। येषाम् च त्वम् बहुमतो। भूत्वा यास्यसि लाघवम्। भूत्वा यास्यसि लाघवम्। भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। अवाच्यवादांश्च बहून्। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। वदिष्यन्ति तवाहिताः। निन्दन्तस्तव सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। निन्दन्तस्तव सामर्थ्यम्। ततो दुःखतरम् नु किम्। ततो दुःखतरम् नु किम्। ततो दुःखतरम् नु किम्। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। युद्धाय कृतनिश्चयः। युद्धाय कृतनिश्चयः। युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा। सुखदुःखे समे कृत्वा। सुखदुःखे समे कृत्वा। लाभालाभौ जयाजयौ। लाभालाभौ जयाजयौ। लाभालाभौ जयाजयौ। ततो युद्धाय युज्यस्व। ततो युद्धाय युज्यस्व। ततो युद्धाय युज्यस्व। नैवं पापमवाप्स्यसि। नैवं पापमवाप्स्यसि। नैवं पापमवाप्स्यसि। एषा ते अभिहिता साङ्ख्ये। एषा ते भिहिता साङ्ख्ये। एषा ते भिहिता साङ्ख्ये। बुद्धिर्योगे त्विमां शृणु। बुद्धिर्योगे त्विमां शृणु। बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ। बुद्ध्या युक्तो यया पार्थ। बुद्ध्या युक्तो यया पार्थ। कर्मबन्धं प्रहास्यसि। कर्मबन्धं प्रहास्यसि। कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति। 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 प्रत्यवायो न विद्यते। प्रत्यवायो न विद्यते। प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य। स्वल्पमप्यस्य धर्मस्य। स्वल्पमप्यस्य धर्मस्य। त्रायते महतो भयात्। त्रायते महतो भयात्। त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। एकेह कुरु नन्दन। एकेह कुरु नन्दन। एकेह कुरु नन्दन। बहुशाखाह्यनन्ताश्च। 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 बुद्धयो व्यवसायिनाम्। बुद्धयो व्यवसायिनाम्। बुद्धयो व्यवसायिना। यामिमां पुष्पितां वाचम्। यामिमां पुष्पितां वाचम्। यामिमां पुष्पितां वाचम्। प्रवदन्त्यविपश्चितः। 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 वेदवादरताः पार्थ। वेदवादरताः पार्थ। वेदवादरताः पार्थ। नान्यदस्तीति वादिनः। नान्यदस्तीति वादिनः। नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपरा। कामात्मानः स्वर्गपरा। कामात्मानः स्वर्गपरा। जन्म कर्म फलप्रदाम्। जन्म कर्म फलप्रदाम्। जन्म कर्म फलप्रदाम्। क्रियाविशेषबहुलाम्। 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 भोगैश्वर्यगतिं प्रति। भोगैश्वर्यगतिं प्रति। भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानाम्। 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 तयापहृतचेतसाम्। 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 व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। समाधौ न विधीयते। समाधौ न विधीयते। समाधौ न विधीयते। त्रैगुण्यविषया वेदा। त्रैगुण्यविषया वेदा। त्रैगुण्यविषया वेदा। निस्त्रैगुण्यो भवार्जुन। निस्त्रैगुण्यो भवार्जुन। निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थो। निर्द्वन्द्वो नित्यसत्त्वस्थो। निर्द्वन्द्वो नित्यसत्त्वस्थो। निर्योगक्षेम आत्मवान्। निर्योगक्षेम आत्मवान्। निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने। यावानर्थ उदपाने। यावानर्थ उदपाने। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते। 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 मा फलेषु कदाचन। मा फलेषु कदाचन। मा फलेषु कदाचन। मा कर्मफलहेतुर्भूः। मा कर्मफलहेतुर्भूः। मा कर्मफलहेतुर्भूः। मा ते सङ्गोऽस्त्वकर्मणि। मा ते सङ्गोऽस्त्वकर्मणि। मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि। योगस्थः कुरु कर्माणि। योगस्थः कुरु कर्माणि। सङ्गं त्यक्त्वा धनञ्जय। सङ्गं त्यक्त्वा धनञ्जय। सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्यसिद्ध्योः समो भूत्वा। सिद्ध्यसिद्ध्योः समो भूत्वा। सिद्ध्यसिद्ध्योः समो भूत्वा। समत्वं योग उच्यते। समत्वं योग उच्यते। समत्वं योग उच्यते। दूरेण ह्यवरं कर्म। दूरेण ह्यवरं कर्म। दूरेण ह्यवरं कर्म। बुद्धियोगाद्धनञ्जय। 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 बुद्धौ शरणमन्विच्छ। बुद्धौ शरणमन्विच्छ। बुद्धौ शरणमन्विच्छ। कृपणाः फलहेतवः। कृपणाः फलहेतवः। कृपणाः फलहेतवः। बुद्धियुक्तो जहातीह। बुद्धियुक्तो जहातीह। बुद्धियुक्तो जहातीह। उभे सुकृतदुष्कृते। उभे सुकृतदुष्कृते। उभे सुकृतदुष्कृते। तस्माद् योगाय युज्यस्व। तस्माद् योगाय युज्यस्व। तस्माद् योगाय युज्यस्व। योगः कर्मसु कौशलम्। योगः कर्मसु कौशलम्। योगः कर्मसु कौशलम्। कर्मजम् बुद्धियुक्ता हि। कर्मजम् बुद्धियुक्ता हि। कर्मजम् बुद्धियुक्ता हि। फलम् त्यक्त्वा मनीषिणः। फलम् त्यक्त्वा मनीषिणः। फलम् त्यक्त्वा मनीषिणः। जन्मबन्धविनिर्मुक्ताः। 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 पदम् गच्छन्त्यनामयम्। पदम् गच्छन्त्यनामयम्। पदम् गच्छन्त्यनामयम्। यदा ते मोहकलिलम्। यदा ते मोहकलिलम्। यदा ते मोहकलिलम्। बुद्धिर्व्यतितरिष्यति। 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 तदा गन्तासि निर्वेदम्। तदा गन्तासि निर्वेदम्। तदा गन्तासि निर्वेदम्। श्रोतव्यस्य श्रुतस्य च। श्रोतव्यस्य श्रुतस्य च। श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते। श्रुतिविप्रतिपन्ना ते। श्रुतिविप्रतिपन्ना ते। यदा स्थास्यति निश्चला। यदा स्थास्यति निश्चला। यदा स्थास्यति निश्चला। समाधावचला बुद्धिः। समाधावचला बुद्धिः। समाधावचला बुद्धिः। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। तदा योगमवाप्स्यसि। अर्जुन उवाच। अर्जुन उवाच। स्थितप्रज्ञस्य का भाषा। स्थितप्रज्ञस्य का भाषा। स्थितप्रज्ञस्य का भाषा। समाधिस्तस्य केशव। समाधिस्तस्य केशव। समाधिस्थस्य केशव। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। स्थितधीः किं प्रभाषेत। किमासीत व्रजेत किम्। किमासीत व्रजेत किम्। किमासीत व्रजेत किम्। श्रीभगवानुवाच। श्रीभगवानुवाच। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। स्थितप्रज्ञस्तदोच्यते। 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 दुःखेष्वनुद्विग्नमनाः। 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 सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। सुखेषु विगतस्पृहः। वीतरागभयक्रोधः। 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 स्थितधीर्मुनिरुच्यते। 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 यः सर्वत्रानभिस्नेहः। यः सर्वत्रानभिस्नेहः। यः सर्वत्रानभिस्नेहः। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि। नाभिनन्दति न द्वेष्टि। नाभिनन्दति न द्वेष्टि। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायम्। यदा संहरते चायम्। यदा संहरते चायम्। कूर्मोऽङ्गानीव सर्वशः। कूर्मोऽङ्गानीव सर्वशः। कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः। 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 तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। विषया विनिवर्तन्ते। निराहारस्य देहिनः। निराहारस्य देहिनः। निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य। रसवर्जं रसोऽप्यस्य। रसवर्जं रसोऽप्यस्य। परं दृष्ट्वा निवर्तते। परं दृष्ट्वा निवर्तते। परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय। यततो ह्यपि कौन्तेय। यततो ह्यपि कौन्तेय। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। इन्द्रियाणि प्रमाथीनि। हरन्ति प्रसभं मनः। हरन्ति प्रसभं मनः। हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य। तानि सर्वाणि संयम्य। तानि सर्वाणि संयम्य। युक्त आसीत मत्परः। युक्त आसीत मत्परः। युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि। वशे हि यस्येन्द्रियाणि। वशे हि यस्येन्द्रियाणि। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः। ध्यायतो विषयान् पुंसः। ध्यायतो विषयान् पुंसः। सङ्गस्तेषूपजायते। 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 सङ्गात् सञ्जायते कामः। सङ्गात् सञ्जायते कामः। सङ्गात् सञ्जायते कामः। कामात् क्रोधोऽभिजायते। कामात् क्रोधोऽभिजायते। कामात् क्रोधोऽभिजायते। क्रोधाद् भवति सम्मोहः। क्रोधाद् भवति सम्मोहः। क्रोधाद् भवति सम्मोहः। सम्मोहात् स्मृतिविभ्रमः। सम्मोहात् स्मृतिविभ्रमः। सम्मोहात् स्मृतिविभ्रमः। स्मृतिभ्रंशात् बुद्धिनाशो। स्मृतिभ्रंशात् बुद्धिनाशो। स्मृतिभ्रंशात् बुद्धिनाशो। बुद्धिनाशात् प्रणश्यति। बुद्धिनाशात् प्रणश्यति। बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु। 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 विषयानिन्द्रियैश्चरन्। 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 आत्मवश्यैर्विधेयात्मा। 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 प्रसादमधिगच्छति। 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 प्रसादे सर्वदुःखानां। प्रसादे सर्वदुःखानां। प्रसादे सर्वदुःखानां। हानिरस्योपजायते। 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 प्रसन्नचेतसो ह्याशु। प्रसन्नचेतसो ह्याशु। प्रसन्नचेतसो ह्याशु। बुद्धिः पर्यवतिष्ठते। बुद्धिः पर्यवतिष्ठते। बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य। नास्ति बुद्धिरयुक्तस्य। नास्ति बुद्धिरयुक्तस्य। न चायुक्तस्य भावना। न चायुक्तस्य भावना। न चायुक्तस्य भावना। न चाभावयतः शान्तिः। न चाभावयतः शान्तिः। न चाभावयतः शान्तिः। अशान्तस्य कुतः सुखम्। अशान्तस्य कुतः सुखम्। अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरताम्। इन्द्रियाणां हि चरताम्। इन्द्रियाणां हि चरताम्। यन्मनोनुविधीयते। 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 तदस्य हरति प्रज्ञाम्। तदस्य हरति प्रज्ञाम्। तदस्य हरति प्रज्ञाम्। वायुर्नावमिवाम्भसि। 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 तस्माद्यस्य महाबाहो। तस्माद्यस्य महाबाहो। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः। निगृहीतानि सर्वशः। निगृहीतानि सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः। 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 तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां। या निशा सर्वभूतानां। या निशा सर्वभूतानां। तस्यां जागर्ति संयमी। तस्यां जागर्ति संयमी। तस्यां जागर्ति संयमी। यस्यां जाग्रति भूतानि। यस्यां जाग्रति भूतानि। यस्यां जाग्रति भूतानि। सा निशा पश्यतो मुनेः। सा निशा पश्यतो मुनेः। सा निशा पश्यतो मुनेः। आपूर्यमाणम्। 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 अचलप्रतिष्ठम्। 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 समुद्रमापः। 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 प्रविशन्ति यद्वत्। प्रविशन्ति यद्वत्। प्रविशन्ति यद्वत्। तद्वत् कामा। तद्वत्कामा। तद्वत्कामा। यं प्रविशन्ति सर्वे। यं प्रविशन्ति सर्वे। यं प्रविशन्ति सर्वे। स शान्तिमाप्नोति। स शान्तिमाप्नोति। स शान्तिमाप्नोति। न कामकामी। न कामकामी। न कामकामी। विहाय कामान्यः सर्वान्। विहाय कामान्यः सर्वान्। विहाय कामान्यः सर्वान्। पुमांश्चरति निःस्पृहः। पुमांश्चरति निःस्पृहः। पुमांश्चरति निःस्पृहः। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। स शान्तिमधिगच्छति। स शान्तिमधिगच्छति। स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ। एषा ब्राह्मी स्थितिः पार्थ। एषा ब्राह्मी स्थितिः पार्थ। नैनां प्राप्य विमुह्यति। नैनां प्राप्य विमुह्यति। नैनां प्राप्य विमुह्यति। स्थित्वा स्यामन्तकालेऽपि। स्थित्वा स्यामन्तकालेऽपि। स्थित्वा स्यामन्तकालेऽपि। ब्रह्मनिर्वाणमृच्छति। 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 ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। साङ्ख्ययोगो नाम। साङ्ख्ययोगो नाम। द्वितीयोऽध्यायः। द्वितीयोऽध्यायः।